आदिशो जगमय अग्निदेवः मनवः सुरक्षतो विश्वेनो देव अवशागमन्निहं भद्रं करणेभिः शृणुयाम देवः भद्रं पश्यमासभियत्र जत्रः स्थिरैरङ्गैश्चुवागुं शतनोभिषेमहि देवी तं यदायुषतमिन्द्रशरद अनिति देवः यत्र नक्षत्रजलसन्दनो नामः पुत्राशो यतनो पितरो भवन्ति मानो मध्यानिकतायुगन्तो अदिति देवरदितिरन्तरिक्षदि वदिति माता च पिता च पुत्रः विश्वे देवः अदितिर्पञ्चजन अदितिर्जातम् अदिति जर्निकत्वं शान्तिः अंतरिक्षगं शान्तिः पृथ्वी शान्तिरापः शान्तिः रोधदयः शान्ति वनस्पतयः शान्ति